प्रिय भक्तों, बुधवार का दिन भगवान गणेश जी का दिन माना गया है। बुधवार के दिन भगवान गणेश जी की पूजा अर्चना विशेष फलदायी होती है। बुधवार के दिन अगर गणेश जी की पूजा अर्चना व गणेश जी के मंत्रों का जाप या श्रवण किया जाता है तो भक्त के जीवन में कभी भी कोई दुख नहीं आता है। भक्त के जीवन में आने वाले विघ्न को गजानन महाराज पहले ही हर लेते हैं। इसीलिए भगवान गणेश जी को विघ्नहर्ता कहा गया है। प्रिय भक्तों, आज हम आपको गजानन महाराज का एक ऐसा दिव्य महामंत्र सुनाने वाले हैं जो आपके सभी दुख दूर कर देगा व आपके जीवन में खुशियां भर देगा। प्रिय भक्तों, इस महामंत्र को प्रतिदिन 108 बार जाप या श्रवण करना विशेष लाभदायक होता है। प्रिय भक्तों, यह मंत्र बहुत ही सरल व आसान है। इस मंत्र का कोई भी जातक जाप या श्रवण बहुत ही आसानी से कर सकता है। प्रिय भक्तों, गणेश जी का यह मंत्र धन, यश, वैभव, सुख, शांति प्रदान करने वाला है। अगर आप इस मंत्र का जाप करने में असमर्थ हैं तो प्रतिदिन इस मंत्र को 108 बार अवश्य श्रवण करें। आप इसे अपने मोबाइल पर चला करके घर में या दुकान में रख दें और इस मंत्र का सच्चे मन से 108 बार श्रवण करें। प्रिय भक्तों, आइए गणेश जी के इस दिव्य महामंत्र को पूरा 108 बार सच्चे मन से सुन लेते हैं। लेकिन उससे पहले गजानन महाराज के सभी भक्तों से एक छोटा सा निवेदन है, वीडियो पसंद आए तो दिल से एक लाइक करिएगा। इसी तरह के कल्याणकारी वीडियो आगे भी देखने के लिए हमारे चैनल मंत्र का ज्ञान को सब्सक्राइब करके कमेंट में जय गजानन महाराज जरूर लिखें। मंत्र है: एकदन्तं महाकायं तप्त काञ्चन सन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकम्। एकदन्तं महाकायं तप्त काञ्चन सन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकम्। एकदन्तं महाकायं तप्त काञ्चन सन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकम्। एकदन्तं महाकायं तप्त काञ्चन सन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकम्। एकदन्तं महाकायं तप्त काञ्चन सन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकम्। एकदन्तं महाकायं तप्त काञ्चन सन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकम्। एकदन्तं महाकायं तप्त काञ्चन सन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकम्। एकदन्तं महाकायं तप्त काञ्चन सन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकम्। एकदन्तं महाकायं तप्त काञ्चन सन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकम्। एकदन्तं महाकायं तप्त काञ्चन सन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकम्। एकदन्तं महाकायं तप्त काञ्चन सन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकम्। एकदन्तं महाकायं तप्त काञ्चन सन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकम्। एकदन्तं महाकायं तप्त काञ्चन सन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकम्। एकदन्तं महाकायं तप्त काञ्चन सन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकम्। एकदन्तं महाकायं तप्त काञ्चन सन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकम्। एकदन्तं महाकायं तप्त काञ्चन सन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकम्। एकदन्तं महाकायं तप्त काञ्चन सन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकम्। एकदन्तं महाकायं तप्त काञ्चन सन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकम्। एकदन्तं महाकायं तप्त काञ्चन सन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकम्। एकदन्तं महाकायं तप्त काञ्चन सन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकम्। एकदन्तं महाकायं तप्त काञ्चन सन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकम्। एकदन्तं महाकायं तप्त काञ्चन सन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकम्। एकदन्तं महाकायं तप्त काञ्चन सन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकम्। एकदन्तं महाकायं तप्त काञ्चन सन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकम्। एकदन्तं महाकायं तप्त काञ्चन सन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकम्। एकदन्तं महाकायं तप्त काञ्चन सन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकम्। एकदन्तं महाकायं तप्त काञ्चन सन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकम्। एकदन्तं महाकायं तप्त काञ्चन सन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकम्। एकदन्तं महाकायं तप्त काञ्चन सन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकम्। एकदन्तं महाकायं तप्त काञ्चन सन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकम्। एकदन्तं महाकायं तप्त काञ्चन सन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकम्। एकदन्तं महाकायं तप्त काञ्चन सन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकम्। एकदन्तं महाकायं तप्त काञ्चन सन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकम्। एकदन्तं महाकायं तप्त काञ्चन सन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकम्। एकदन्तं महाकायं तप्त काञ्चन सन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकम्। एकदन्तं महाकायं तप्त काञ्चन सन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकम्। एकदन्तं महाकायं तप्त काञ्चन सन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकम्। एकदन्तं महाकायं तप्त काञ्चन सन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकम्। एकदन्तं महाकायं तप्त काञ्चन सन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकम्। एकदन्तं महाकायं तप्त काञ्चन सन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकम्। एकदन्तं महाकायं तप्त काञ्चन सन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकम्। एकदन्तं महाकायं तप्त काञ्चन सन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकम्। एकदन्तं महाकायं तप्त काञ्चन सन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकम्। एकदन्तं महाकायं तप्त काञ्चन सन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकम्। एकदन्तं महाकायं। तप्तकाञ्चन सन्निभं लम्बोदरं विशालाक्षं वन्देऽहं गणनायकम्। एकदन्तं महाकायं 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 तप्तकाञ्चनसन्निभं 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 लम्बोदरं विशालाक्षं वन्देऽहं गणनायकम्।